नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः अवदत् यत् भारतं फिलीपीन्स् देशस्य राष्ट्रियसम्प्रभुत्वं निर्वाहयितुं प्रयत्नानां समर्थनं करोति। मनीलानगरे फिलीपीन्स् देशस्य विदेशमन्त्री एनरिक मेनालो इत्यनेन सह पत्रकारान् सम्बोधयन् सः अवदत् यत् प्रत्येकं देशस्य राष्ट्रियसम्प्रभुत्वं निर्वाहयितुं प्रवर्तयितुं च अधिकारः अस्ति। ध्यातव्यं वर्तते यत् दक्षिणचीनसागरे चीनदेशेन सह फिलीपीन्स् देशस्य समुद्रविवादस्य अनन्तरं विदेशमन्त्रिणः एतत् वक्तव्यम् आगतम्। निर्वाचनायोगः सी-विजिल ऐप् इत्यमाध्यमेन निर्वाचनप्रक्रियायाः निकटतया निरीक्षणं कुर्वन् अस्ति। अयम् अनुप्रयोगः आदर्श आचारसंहितायाम् उल्लङ्घनस्य अभिलेखार्थं प्रतिवेदनार्थं समाधानार्थं चास्ति। भारतीयतटरक्षक ICG संस्थायाः विशेषप्रदूषणनियन्त्रणविमानं समुद्रपेहेरेदार इति आसियानदेशेषु फिलीपीन्स् देशस्य मनीलाखाडीं प्राप्तवान्। प्रधानमन्त्री नरेन्द्र मोदी बेल्जियम देशस्य प्रधानमन्त्री एलेक्जेण्डर डी क्रो इत्यनेन सह दूरभाषेण भाषितवान्। उभौ नेतारौ व्यापारः, निवेशः, स्वच्छप्रौद्योगिकी, अर्धचालकः, औषधं, हरितहाइड्रोजनं च इत्यादिषु विभिन्नक्षेत्रेषु द्विपक्षीयसम्बन्धम् अधिकं सुदृढं कर्तुम् उपायानां विषये चर्चां कृतवन्तौ। अमेरिकादेशस्य बाल्टिमोर् नगरे वायुविमानेन आहतः फ्रान्सिस् स्कॉट सेतुः। अनेन सेतोः विशालः भागः पतितः। अनेकानि वाहनानि च नद्यां पतितानि सन्ति। प्राप्तवार्तानुसारं शीतस्य न्यूनदृश्यतायाः च कारणेन उद्धारकार्यं बाधितं जातम्। उद्धारकर्मचारिणः प्रायः 20 जनानाम् अन्वेषणं कृतवन्तः। भाजपादलेन 6 विद्रोहिणः पूर्वकाङ्ग्रेस् विधायकाः स्वविधानसभाक्षेत्रेभ्यः निर्वाचनाय चिताः। सदस्यता स्वीकरणस्य दिवसत्रयानन्तरं भौमवासरे भाजपादलेन निर्वाचनपत्रप्रदानस्य घोषणा कृता। हिमाचलकाङ्ग्रेसदलस्य प्रदेशाध्यक्षा प्रतिभासिंहः मण्डीतः लोकसभानिर्वाचनं प्रतिस्पर्धयितुं शक्नोति। प्रतिभासिंहेन एतत् सूचितमस्ति। प्रतिभासिंहः अवदत् यत् शीर्षनेतृत्वं यत्किमपि निर्णयं करिष्यति तत् तया स्वीकृतं भविष्यति। अस्मात् पूर्वमपि सा सर्वान् निर्वाचनान् केवलं शीर्षनेतृत्वस्य निर्देशेन एव प्रतिस्पर्धितवती आसीत् इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटकं himsanskrit.com इति पश्यन्तु। जयतु संस्कृतं, जयतु भारतम्।